तूफानों से आंख मिलाओ सैलाबों पर वार करो। तूफानों से आंख मिलाओ सैलाबों पर वार करो। मल्लाहों का चक्कर छोड़ो, तैर के दरिया पार करो। जी हाँ दोस्तों, समुद्र इव गंभीरम ऐसा आयुर्वेद शास्त्र है। आपको किसी और को शरण जाने की कोई ज़रूरत नहीं है। इस दरिया को, इस समंदर को पार करना है तो एक चरक ही काफ़ी है। द्वादश सहस्री संहिता है ये। इसको समझ पाना, जान पाना, इसके लिए एक जन्म काफ़ी नहीं है। लेकिन पारायण एक ऐसा तरीका है जिससे हम चरक की भावनाओं को, चरक की अनकही बातों को समझ सकते हैं और हमारी प्रैक्टिस में, हमारे जीवन में एक नए आयाम को छू सकते हैं। तो बहुत ही खूबसूरत हमारा पारायण का ये सिलसिला चल रहा है। आज इसे और आगे बढ़ाते हैं। शारीर स्थान की आज हम शुरुआत करने जा रहे हैं। तो आइए शुरुआत करते हैं आतुर रक्षा स्तोत्र से आज का पारायण। कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां। नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वां ते नमस्कृताः। पान्तु त्वन्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन् ते पर्जन्या अभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डनं। चक्षुः सूर्यदिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव। वेतस्त्वाप्यायन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानि ते पान्तु देहं तव वसुन्धरा। वैश्वानरश्व पातु विष्णुस्तव पराक्रमं। पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो। एता देहे विशेषेण तव नित्या हि देवताः। एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि। स्वस्ति ते भगवान् ब्रह्मा स्वस्ति देवाश्च कुर्वतां। स्वस्ति अग्निश्चैव वायुश्च स्वस्ति देवास इन्द्रगाः। पितामह कृता रक्षा स्वस्ति आयुर्वर्धतां तव। ईतयस्ते प्रशाम्यन्तु सदा भवगतव्यथाः इति स्वाहा। एतैर्वेदात्मकैर्मन्त्रैः कृत्या व्याधिविनाशनैः मयैव कृतरक्षस्त्वं दीर्घमायुरवाप्नुहि। दीर्घमायुरवाप्नुहि। शारीरस्थानं प्रथमोऽध्यायः अथातः कतिधा पुरुषीयं शारीरं व्याख्यास्यामः इति हस्माः भगवान् आत्रेयः। कतिधा पुरुषो धीमन् धातुभेदेन भिद्यते। पुरुषः कारणं कस्मात् प्रभवा पुरुषस्य कः। किमज्ञोऽन्यः स नित्याः किं नित्यो निदर्शितः। प्रकृतिः का विकाराख्ये किं लिङ्गं पुरुषस्य च। निष्क्रियं च स्वतन्त्रं च वशिनं सर्वगं विभुम्। वदन्ति आत्मानम् आत्मज्ञाः क्षेत्रज्ञं साक्षिणं तथा। निष्क्रियस्य क्रिया तस्य भगवन् विद्यते कथं। स्वतन्त्रश्च एदन् निष्ठासु कथं योनिषु जायते। वशी यद्य सुखैः कस्माद् भावे आक्राम्यते बलात्। सर्वा सर्वगतत्वाच्च वेदना किन्न वेत्ति सः। न पश्यति विभु कस्मात् शैलकुड्यातिरस्कृतं। क्षेत्रज्ञाः क्षेत्रमथवा किं पूर्वम् इति संशयाः। ज्ञेयं क्षेत्रं विना पूर्वं क्षेत्रज्ञो हि न युज्यते। क्षेत्रं च यदि पूर्वं स्यात् क्षेत्रज्ञाः स्याद् शाश्वताः। साक्षिभूतश्च कस्यायं कर्ता ह्यन्यो न विद्यते। स्यात् कथं च विकारस्य विशेषो वेदनाकृतः। अथ चार्दस्य भगवन् तिस्त्रुणा कामचिकित्सति। अतीतां वेदनां वैद्यो वर्तमानां भविष्यतिं। भविष्यन्त्या असंप्राप्तिरतीताया अनागमः। सांप्रतिक्या अपि स्थानं नास्त्यर्थे संशयो यतः। कारणं वेदनानां किम् अधिष्ठानमुच्यते। क्वचेता वेदना सर्वा निवृत्तिं यान्ति शेषुताः। सर्ववित् सर्वसन्न्यासी सर्वसंयोगनिस्तृताः। एकप्रशान्तो भूतात्मा कैलिङ्गैरुपलभ्यते इति अग्निवेशस्य वचः श्रुत्वा मतिमतां वरः। सर्वं यथावत् प्रोवाच प्रशान्तात्मा पुनर्वसुः। खादे चेतना षष्ठा धातवा पुरुषा स्मृता। चेतना धातुरपि एकाः स्मृत पुरुषसंज्ञकाः। पुनश्च धातुभेदेन चतुर्विंशतिका स्मृतः। मनोदशेन्द्रियाणि अर्थाः प्रकृतिश्च अष्टधातुकी। लक्षणं मनसो ज्ञानस्य अभावो भाव एव च।
सति आत्मेन्द्रियार्थानां सन्निकर्षेण वर्तते वैवृत्त्यात् मनसो ज्ञानं सन्निध्यात् तच्च वर्तते अनुत्वम् अथ च एकत्वं द्वौ गुणौ मनसा स्मृतौ चिन्त्यं विचार्यम् उय्यं च ध्येयं सङ्कल्प्यमेव च यत्किञ्चित् मनसो ज्ञेयं तत्सर्वं हि अर्थसंज्ञकम् इन्द्रिय अभिग्रह कर्म मनसा स्वस्य निग्रहाः ऊहो विचारश्च ततः परं बुद्धि प्रवर्तते इंद्रियेण इंद्रियार्थो हि समनस्केन गृह्यते कल्प्यते मनसा तूर्ध्वं गुणतो दोषतोऽथवा जायते विषये तत्र या बुद्धिर्निश्चयात्मिका व्यवस्थिति तया वक्तुं कर्तुं वा बुद्धिपूर्वकम् एकेकाधिकयुक्तानि खादीनानि इन्द्रियाणि तु पञ्चकर्माणुमेयानि येभ्यो बुद्धिः प्रवर्तते हस्तौ पादौ गुदोपस्थं वागीन्द्रियम् अथापि च कर्मेन्द्रियाणि पञ्च एव पादौ गमनकर्मणि पायुपस्थं विसर्गार्थं हस्तौ ग्रहणधारणे जिह्वा वागीन्द्रियं वाक् च सत्या ज्योतिस्तमोऽनुर्जा महाभूतानि खं वायु अग्निरापाक्षितिस्तथा शब्दस्पर्शश्च रूपञ्च रसो गन्धश्च तद्गुणाः तेषाम् एकैकगुणः पूर्वो गुणबुद्धि परे परे पूर्वापूर्वगुणश्चैव क्रमशो गुणेषु स्मृतः खरद्रवचल उष्णत्वं भूजाला अनिल तेजसाम् आकाशस्य प्रतिघातो दृष्टं लिंगं यथाक्रमं लक्षणं सर्वम् एव एतत् स्पर्शनेन्द्रियगोचरं स्पर्शनेन्द्रियविज्ञेयः स्पर्शो हि स विपर्ययः गुणा शरीरे गुणिनां निर्दिष्टा छिन्नमेव च अर्थाः शब्दादयो ज्ञेया गोचरा विषया गुणाः या यद् इन्द्रियम् आश्रित्य जन्तुर्बुद्धिः प्रवर्तते याति सा तेन निर्देशं मनसा च मनोभवा भेदात् कार्येन्द्रियर्थानां वह्यावै बुद्धया स्मृतः आत्मेन्द्रियमनो अर्थानाम् एकेका सन्निकर्षजा अङ्गुल्य अङ्गुष्ठतलजस्तन्त्री वीणा नखोद्भवः दृष्टा शब्दो यथा बुद्धिर्दृष्टा संयोगजा तथा बुद्धीन्द्रियमनो अर्थानां विद्याद्योगधरं परं चतुर्विंशतिको हि एष राशि पुरुषसंज्ञकाः रजस्तमोभ्यां युक्तस्य संयोगो अयमनत्ववान् ताभ्यां निराकृताभ्यां तु सत्त्वबुद्ध्या निवर्तते अत्र कर्मफलं चात्र ज्ञानं चात्र प्रतिष्ठितम् अत्र मोहा सुखं दुःखं जीवितं मरणं स्वतः एव यो वेद तत्त्वेन स वेद प्रलयोदयौ पारम्पर्यं चिकित्साञ्च ज्ञातव्यं यच्च किञ्चन भास्तमः सत्यमनृतं वेदाः कर्मशुभाशुभं न स्युः कर्ता च बोद्धा च पुरुषो न भवेद्यदि नाशयो न सुखं न अर्तिर्न गतिर्न वाक् न विज्ञानं न शास्त्राणि न जन्म मरणं न बन्धो न च मोक्षाः स्यात् पुरुषो न भवेद्यदि कारणं पुरुषस्तस्मात् कारणैर्हृदाहृताः न च एतत्कारणम् आत्मा स्याद्बाधया स्युरहेतुकाः न चेषु सम्भवे ज्ञानं न च तैः स्यात् प्रयोजनम् कृतं मृद्दण्डचक्रैश्च कुम्भकाराद्धृते घटं कृतं मृत्तृणकाष्ठैश्च गृहकाराद्विना गृहं यो वदेत् स वदेदिहं सम्भूय करणैः कृतं विना कर्तारमज्ञानाद् युक्त्या आगमबहिष्कृतः कारणं पुरुषाः सर्वैः प्रमाणैः उपलभ्यते येभ्यः प्रमेयं सर्वेभ्यः आगमेभ्यः प्रमीयते न ते तत्सदृशात् तु अन्ये पारम्पर्यसमुत्थितः सारूप्याद्येत एव इति निर्दिश्यन्ते नवानवः भावास्तेषां समुदयो निरीशा सत्त्वसंज्ञकाः कर्ता भोक्ता न स पुमान् इति केचिद्वयस्थिताः तेषाम् अन्यैः कृतस्यान्ये भावा भावेर्नवा फलं भुञ्जते सदृशा प्राप्तं यैः आत्मा न उपदिश्यते करणान्यन्यता दृष्टा कर्तु कर्ता स एव तु कर्ता हि करण्यैर्युक्ताः कारणं सर्वकर्मणाम् निमेषकालात् भावानां काला शीघ्रतरोत्ते भग्नानां न पुनर्भावाः कृतं नान्यमुपैति च मतं तत्त्वविदाम् एतद्यात् तस्मात् स कारणं क्रियोपभोगे भूतानां नित्यपुरुषसंज्ञकाः अहङ्काराफलं कर्म देहान्तर्गतिस्मृतिः विद्यते सति भूतानां कारणे देहमन्तरा प्रभवो न हि अनादितत्वाद् विद्यते परमात्मनः पुरुषो राशिसंज्ञस्तु मोह इच्छा द्वेष कर्मजाः आत्माज्ञः करणैर्योगान् ज्ञानं त्वस्य प्रवर्तते करणानाम् एवमल्याद् योगाद्वा न वर्तते पश्यतोऽपि यथा दर्शे संक्लिष्टे नास्ति दर्शनं तत्त्वं जले वा कलुषे च तस्य चेतस्य उपहते तथा करणानि मनोबुद्धिर्बुद्धिकर्मेन्द्रियाणि च कर्तु संयोगजं कर्म वेदना बुद्धिरेव च न एका प्रवर्तते कर्तुं भूतात्मा नाश्नुते फलं संयोगाद् वर्तते सर्वं तमृते नास्ति किञ्चन न हि एको वर्तते भावो वर्तते नपि अहेतुकाः शीघ्रगतत्वात् स्वभावात् भावान व्यतिवर्तते अनादि पुरुषो नित्यो विपरीतस्तु हेतुजाः सदकारणवन्नित्यं दृष्टं हेतुजमन्यथा तदेव भावाद्ग्राह्यं नित्यत्व न कुतश्चन भावात् ज्ञेयं तद्व्यक्तं
अचिन्त्यं व्यक्तमन्यथा अव्यक्तम् आत्मा क्षेत्रज्ञाः शाश्वतो विभुरव्ययाः तस्माद् अन्यद् यद्व्यक्तं वक्ष्यते च अपरं द्वयं व्यक्तम् इन्द्रियकं च एव गृह्यन्ते तद् इन्द्रिय इन्द्रियैः अतो अन्यत् पुनरव्यक्तं लिङ्गग्राह्यम् अतीन्द्रियं खादिनी बुद्धिर् अव्यक्तम् अहङ्कारास्तथाष्टमः भूतप्रकृतिरुद्दिष्टा विकारश्च एव षोडश बुद्धीन्द्रियाणि पञ्चैव पञ्चकर्मेन्द्रियाणि च समनस्काश्च पञ्चार्था विकारा इति संज्ञिताः इति क्षेत्रं समुद्दिष्टं सर्वम् अव्यक्तवर्जितम् अव्यक्तम् अस्य क्षेत्रस्य क्षेत्रज्ञं ऋषयो विदुः जायते बुद्धिरव्यक्तात् बुद्ध्या अहम् इति मन्यते परं खादिन्य अहंकाराद् उत्पद्यन्ते यथाक्रमं ततः संपूर्ण सर्वांगो जातो अभ्युदित उच्यते पुरुष प्रलये चैष्टैः पुनर्भावैर्वियुज्यते अव्यक्ताद् व्यक्ततां याति व्यक्ताद् अव्यक्ततां पुनः रजस्तमोभ्याम् अवृष्टचक्रवत् परिवर्तते येषां द्वन्द्वे परासक्तिरहंकारा परश्चर्ये उदय प्रलयौ तेषां न तेषां ये त्वतोऽन्यथा प्राणापानौ निमेषाद्या जीवनं मनसो गतिः इन्द्रियान्तरसञ्चाराः प्रेरणं धारणं च यत् देशान्तर्गति स्वप्ने पञ्चत्वग्रहणं तथा दृष्टस्य दक्षिणे अक्षुणा सव्यनावगवस्तथा इच्छा द्वेषा सुखं दुःखं प्रयत्नश्चेतना धृतिः बुद्धिस्मृतिरहङ्कारो लिङ्गानि परमात्मनः यस्मात् समुपलभ्यन्ते लिङ्गानि एतानि जीवताः न मृतस्यात्मलिङ्गानि तस्माद् आहुर्महर्षयः शरीरं हि गते तस्मिन् शून्य आगारमचेतनं पञ्चभूतावशेषत्वात् पञ्चत्वं कथमुच्यते अचेतनं क्रियावच्च मनश्चेतयिता परः युक्तस्य मनसा तस्य निर्दिश्यन्ते विभोक्रियाः चेतनावन्यतश्चात्मा ततः कर्ता निरुच्यते अचेतनत्वाच्च मना क्रियावत् अपि न उच्यते यथा स्वेन आत्मना आत्मानं सर्वासु योनिषु प्राणैस्तन्त्रयन्ते प्राणी न हि अन्योस्तस्य तंत्रकाः वशी तत्कुरुते कर्म तत्कृत्वा फलमश्नुते वशी चेता समाधत्ते वशी सर्वं निरस्यति देहि सर्वगतो अपि आत्मा स्वे स्वे संस्पर्शनेन्द्रिये सर्वाश्रयस्थास्तु न आत्मा तो वेत्ति वेदनाः विभुत्वम् अत एव अस्य यस्मात् सर्वगतो महान् मनसश्च समाधानात् पश्चात् आत्मा तिरस्कृतम् नित्यानुबन्धं मनसा देह कर्मानुपातिना सर्वयोनिगतं विद्यात् एकयोनावपि स्थितम् आदिर्नास्त्यात्मनः क्षेत्रपारम्पर्यमनादिकम् अतस्तयोराणि तत्त्वात् किं पूर्वम् इति न उच्यते निः साक्षित्युच्यते न ज्ञाः साक्षित्वात्मा यतः स्मृताः सर्वे भावा हि सर्वेषां भूतानाम् आत्मसाक्षिकाः न एकाः कदाचित् भूतात्मा लक्षणैः उपलभ्यते विशेषो अनुपलभ्यस्य तस्य नैकस्य विद्यते संयोगपुरुषस्य इष्टो विशेषो वेदना कृतः वेदना यत्र नियता विशेषस्तत्र तत्कृतः चिकित्सते भिषक् सर्वा स्त्रीकाला वेदना इति यया युक्त्या वदन्त्येके सा युक्तिरुपधार्यतां पुनस्तच्छिरसा शूलं ज्वरः स पुनरागतः पुनः सकाशो बलवांश्छर्दी सा पुनरागता एवि प्रसिद्धवचनैः अतीतागमनं मतं कालाश्च अयम् अतीतानाम् अर्तिनां पुनरागतः तमर्तिकालमुद्दिश्य भेषजं यत् प्रयुज्यते अतीतानां प्रशमनं वेदनानां यत्तदुच्यते आपस्तः पुनरागुर्म याभिशस्यं पुराहतम् यथा प्रक्रियते स हेतु प्रतिकर्म तथाश्रये पूर्वरूपं विकाराणां दृष्ट्वा प्रादुर्भविष्यतां या क्रिया क्रियते सा च वेदनां हन्ति अनागतां पारम्पर्यानुबद्धस्तु दुःखानां विनिर्वर्तते सुखहेतुपचारेण सुखं चापि प्रवर्तते न समायान्ति वैषम्यं विषमा समतान्न च हेतुभिः सदृशां नित्यं जायन्ते देहधातवाः युक्तिम् एतां पुरस्कृत्य त्रिकालां वेदनां भिषक् हन्तीत्युक्तं चिकित्सा तु नैष्ठिकीया विनोपदा उपदा हि परो हेतुर्दुःखाश्रयप्रदाः त्यागा सर्वोपदानां च सर्वदुःख व्यपोहकाः कोशकारो यथा हि अंशु अनुत्पादत्ते उपादत्ते तथा अर्थेभ्यस्तृष्णामज्ञः सदा तुरः यस्तु अग्निकल्पनार्थान्यो ज्ञात्वा तेभ्यो निवर्तते अनारम्भादसंयोगात् तं दुःखं न उपतिष्ठते धीधृति स्मृति विभ्रंशा सम्प्राप्ति कालकर्मणाम् असात्म्या अर्थगमश्चेति ज्ञातव्या दुःखहेतवाः विषमभिनिवेशो यो नित्यानित्ये हिताहिते नियास बुद्धिविभ्रंशाः समं बुद्धिर्हि पश्यति विषयप्रवणं सत्वं धृतिभ्रंशात् न शक्यते नियन्तुमहितादर्थात् धृतिर्हि नियमात्मिका तत्त्वज्ञाने स्मृतिर्यस्य रजमोहावृतात्मनः भ्रश्यते स स्मृतिभ्रंशात् स्मर्तव्यं हि स्मृतौ स्थितं धीधृतिस्मृतिविभ्रष्टा कर्म यत् कुरुते शुभं प्रज्ञापराधं तं विद्यात् सर्वदोषप्रकोपणम् उदीरणं गतिम्
गतिमताम् उदीर्णानां च निग्रहा सेवनं साहसानां च नारीणां च अतिसेवनं कर्मकालातिपातश्च मिथ्यारम्भश्च कर्मणां विनयाचारलोपश्च पूज्यानां च अभिघर्षणं ज्ञातानां स्वयम् अर्थानाम् अहितानां निषेवनं परमोन्मादिकानां च प्रत्ययानां निषेवनम् अकालदेशसञ्चारौ मैत्री संक्लिष्टकर्मभिः इन्द्रियोपक्रम क्रमोक्तस्य सद्वृत्तस्य च वर्जनम् ईर्ष्यामानभयक्रोध लोभमोह मदभ्रमाः तज्जं वा कर्म यत् क्लिष्टं क्लिष्टं यद्देहकर्म च यच्च अन्यत् ईदृशं कर्म रजो मोह समुत्थितं प्रज्ञापराधं तं शिष्टा ब्रुवते व्याधिकारणं बुद्ध्या विषमविज्ञानं विषमं च प्रवर्तनं प्रज्ञापराधं जानीयात् मनसो गोचरं हि यत् निर्दिष्टा काल संप्राप्तिर्व्याधीनां व्याधिसंग्रहे चय प्रकोप प्रशमा पित्तादीनां यथा पुरा मिथ्याति हीनलिंगाश्च वर्षान्ता रोगहेतवाः जीर्णभुक्त प्रजीर्णा अन्नकाल कालस्थितिश्चया पूर्वमध्यापराह्नाश्च रात्र्यायामस्त्रयश्चर्ये एषु कालेषु नियता ये रोगास्ते च कालजाः अन्योद्युष्को द्व्यग्राही तृतीय चतुर्थकौ स्वे स्वे काले प्रवर्तन्ते काले हि येषां बलागमः एते च अन्ये च ये केचित् कालजा विविधा गदाः अनागते चिकित्सास्ते बलकालौ विजानता कालस्य परिणामेन जरा मृत्युनिमित्तजाः रोगाः स्वाभाविका दृष्टाः स्वभावो निष्प्रतिक्रियाः निर्दिष्टं दैवशब्देन कर्म यत्पौर्वदेहिकं हेतुस्तदपि कालेन रोगाणाम् उपलभ्यते न हि कर्म महत् किंचित् फलं यस्य न भुज्यते क्रियाग्ना कर्मजा रोगा प्रशमं यान्ति तत्क्षयात् अत्युग्र शब्द श्रवणात् सर्वशो न च शब्दानां च अतिहीनानां भवन्ति श्रवणात् जडाः परुषो उद्भीषण अशस्त अप्रिय व्यसनसूचकैः शब्दैः श्रवणसंयोगो मिथ्या संयोग उच्यते असंस्पर्शो अतिसंस्पर्शो हीनस्पर्श एव च स्पृश्याणां संग्रहेण उक्ताः स्पर्शनेन्द्रियबाधकाः यो भूतविश्ववातानां अकालेनागतश्रयः स्नेहशीतोष्णसंस्पर्शो मिथ्या योगास उच्यते रूपाणां भासवतां दृष्टिर्विनश्यत्यतिदर्शनात् दर्शनाच्चतिसूक्ष्माणां सर्वशस्त्र अपि अदर्शनात् दुष्टैर्भैरव विभत्स दूर अतिश्लिष्ट दर्शनात् तामसानां च रूपाणां मिथ्या संयोग उच्यते अत्यादानम् अनादानम् ओकसात्म्याधिविश्रयत् रसानां विषम आदानम् अल्पादानं च दूषणम् अतिमृद्वते अतितीक्ष्णानां गन्धानाम् उपसेवनम् असेवनं सर्वशस्त्रघ्राणेन्द्रियविनाशनं पूतिभूतविषद्विष्टा गन्धा ये च अपि अनार्तवाः तैर्गन्धैर्घ्राणसंयोगो मिथ्यायोगास उच्यते इति असात्म्यार्थसंयोगास्त्रिविधो दोषकोपनाः असात्म्यम् इति तद्विद्यात् यत्न याति सह आत्मतां मिथ्यातिहीन योगेभ्यो यो व्याधिरुपजायते शब्दादीनां स विज्ञेय व्याधिरेन्द्रियको बुधैः वेदनानाम् अशान्तानाम् इत्यते हेतवः स्मृतः सुखहेतुः समस्तु एकाः समयोगाः सुदुर्लभाः न इन्द्रियाणि न च एव अर्थाः सुखदुःखस्य हेतवाः हेतुस्तु सुखदुःखस्य योगो दृष्टश्चतुर्विधः सन्ति इन्द्रियाणि सन्त्यर्था योगो न चास्ति न सुखं कारणं तस्माद् योग एव चतुर्विधः नात्मेन्द्रियं मनो बुद्धिं गोचरं कर्म वा विना सुखदुःखं यथा यच्च बोद्धव्यं तथोच्यते स्पर्शनेन्द्रिय संस्पर्शाः स्पर्शो मानस एव च द्विविधा सुखदुःखानां वेदनानां प्रवर्तकाः इच्छा द्वेषात्मिका तृष्णा सुखदुःखात् प्रवर्तते तृष्णा च सुखदुःखानां कारणं पुनरुच्यते उपादत्ते हि सा भावान् वेदनाश्रयसंज्ञकान् स्पृश्यते न उपादाने नास्पृष्टो वेत्ति वेदनाः वेदनानाम् अधिष्ठानं मनोदेहश्च स इन्द्रिया केशलोम नखाग्र अन्नमल द्रवगुणैर्विना योगे मोक्षे च सर्वासां वेदनानां प्रवर्तनं मोक्षे निर्वृत्तिर्निशेषा योगो मोक्षप्रवर्तकः आत्मेन्द्रियमनोऽर्थानां सन्निकर्षात् प्रवर्तते सुखदुःखम् अनारम्भाद् आत्मस्थे मनसि स्थिरे निवर्तते तद् उभयं वशित्वं च उपजायते स शरीरस्य योगज्ञास्तं योगमृषयो विदुः आवेशश्चेतसो ज्ञानम् अर्थानां छन्दता क्रिया दृष्टिश्रोत्रं स्मृति कान्तिर् इष्टतश्च अपि दर्शनम् इति अष्टविधम् आख्यातं योगिनां बलमेश्वरम्
शुद्ध सत्व समाधानात् तत्तत्सर्वम् उपजायते। मोक्षो रजस्तमो अभावात् फलवत् कर्म संशयात् वियोगा सर्वसंयोगै अपुनर्भव उच्यते। सताम् उपासनं सम्यक् असतां परिवर्जनं व्रतचर्य उपवासौ च नियमाश्च पृथक्विधाः। धारणं धर्मशास्त्राणां विज्ञानं विजने रतिः विषयेषु अरतिर्मोक्षे व्यवसाया पराधृतिः। कर्मणाम् असमारम्भाः कृतानां च परीक्षयाः नैष्क्रम्यम् अनहङ्काराः संयोगे भयदर्शनं मनोबुद्धिसमाधानम् अर्थतत्त्वपरीक्षणं तत्त्वस्मृतेरुपस्थानात् सर्वम् एतत् प्रवर्तते। स्मृति सत्सेवनाद्यैश्रद्धृतेरन्तेरुपाजयते उपजायते स्मृत्वा स्वभावभावानां स्मरन् दुःखात् प्रमुच्यते। वक्ष्यन्ते कारणान्याष्टौ स्मृतिर्यै उपजायते निमित्तरूपग्रहणात् सादृश्यात् सविपर्ययात् सत्त्वानुबन्धात् अभ्यासात् ज्ञानयोगात् पुनःश्रुतात् दृष्टश्रुतनुभूतानां स्मरणात् स्मृतिरुच्यते। एतद् एकम् अयं मुक्तैः मोक्षस्य दर्शितं तत्त्वस्मृतिबलं येन गता न पुनरागताः। अयनं पुनराख्यातम् एतद् योगस्य योगिभिः सङ्ख्यातधर्मैः साङ्ख्यैश्च मुक्तेर्मोक्षस्य चायनं सर्वं कारणवद्दुःखम् अस्वं च अनित्यमेव च न चात्मकृतकं तद्धि तत्र च उत्पद्यते स्वतः। यावत् न उत्पद्यते सत्या बुद्धेर्नेतरदहं यया न एतममेति विज्ञाय सर्वम् अतिवर्तते। तस्मिन्नश्चरम् असन्न्यासे स मूला सर्ववेदनाः स संज्ञाज्ञानविज्ञाना निवृत्ति या अन्त्यशेषताः। अतः परं ब्रह्मभूतो भूतात्मा न उपलभ्यते निःसृताः सर्वभावेभ्यश्चिन्नं यस्य न विद्यते। ज्ञानं ब्रह्मविदां चात्र न अद्यस्तज्ञातुमर्हति। तत्र श्लोकाः प्रश्नः पुरुषम् आश्रित्य त्रयोविंशतिरुत्तमाः कतिधा पुरुषे अस्मिन् त्रिर्णिस्तास्तत्वदर्शिना इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते शारीरस्थाने कतिधा पुरुषं शारीरं नाम प्रथमोऽध्यायः। द्वितीयोऽध्यायः अथातो अतुल्यगोत्रीयं शारीरं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। अतुल्यगोत्रस्य रजक्षयान्ते रहो विसृष्टं मिथुनीकृतस्य किं स्यात् चतुष्पात् प्रभवं च षड्भ्यो यत्श्रीषु गर्भत्वमुपैति पुंसाः शुक्रं तदस्य प्रवदन्ति धीरा यद्धीयते गर्भसमुद्भवाय वायवग्निभूम्यम्बुगुणपादवत्तत् षड्भ्यो रसेभ्यः प्रभवश्च तस्य सम्पूर्णदेहा समये सुखं च गर्भ कथं केन च जायते स्त्री गर्भं चिराद्विन्दति स प्रजापि भूत्वा अथवा नश्यति केन गर्भा शुक्रासुरकात्माशयकालसम्पद्यस्योपचाराश्च हिते गर्भश्च काले च सुखी सुखं च सञ्जायते सम्परिपूर्णदेहाः योनिप्रदोषात् मनसोऽभितापा शुक्रासृगाहार विहार दोषात् अकाल योगात् बलसंक्षयाच्च गर्भं चिराद्विन्दति स प्रजापि असृक् विरुद्धं पवनेन नार्या गर्भं निवसन्त्यबुधा कदाचित् गर्भस्य रूपं हि करोति तस्या तत्सृक् स्रवि विवर्धमानं तदग्निसूर्यश्रमशोकरागै उष्णान्नपाणैरथवा प्रवृत्तं दृष्ट्वा सृगैकं न च गर्भसौद्यं केचित् नराभूतद्रुतं वदन्ति ओजोषराणां रजनीचराणाम् आहार हेतोर्न शरीरमिष्टं गर्भं हरेयुर्यदि तेन मातुर्लब्धावकाशा न हरेयुरोजाः कन्यासुतं वा सहितौ पृथग्वा सुतौ सुते वा तनयान् बहून् वा कस्मात् प्रसूते सुचिरेण गर्भम् एको अभिवृद्धिं च यमे अभ्युपैति रक्तेन कन्यामधिकेन पुत्रं शुक्रेण तेन द्विविधा कृतेन बीजेन कन्यां च सुतं च सूते यथा स्वबीजान्यतराधिकेन शुक्राधिकं द्वैधम् उपैति बीजं यस्या सुतौ सा सहितौ प्रसूते रक्ताधिकं वा यदि भेदमेति द्विधा सुते सा सहिते प्रसूते भिन्नति यावद् बहुधा प्रपन्ना शुक्रार्तवं वायुरति प्रवृद्धा तावन्त्य अपत्यानि यथा विभागं कर्मात् कान्यस्वशात् प्रसूते आहारमाप्नोति यदा न गर्भा शोषं समाप्नोति परिसृतिं वा तं स्त्री प्रसूते सुचिरेण गर्भं पुष्टो यदा वर्षगणैरपि स्यात् कर्मात् कत्वाद्विष मांशभेदा शुक्रासृजोर्वृद्धिमुपैति कुक्षौ एकोऽधिको न्यूनतरो द्वितीय एवं यमेऽप्यधिको विशेषा
कस्माद्विरेता पवनेन्द्रियो वा संस्कारवाही नरनारिषण्डौ वक्री तथेर्षाभिरति कथं वा सञ्जायते वातिकषण्डको वा बीजात् समांशादुपतप्तबीजात् श्रीपुंसलिङ्गे भवति द्विरेताः शुक्राशयं गर्भगतस्य हत्वा करोति वायुपवनेन्द्रियत्वं शुक्राशयद्वारविघट्टनेन संस्कारवाहं कुरुते निलश्च मन्दाल्पबीजावबलावहर्षौ क्लीबौ च हेतुर्विकृतिद्वयस्य मातुर्व्यवाय प्रतिघेन वक्री स्याद् बीजदौर्बल्यतया पितुश्च ईर्षा विभूतावपि मन्दहर्षा विप्यारेतरे वदन्ति हेतुं वायवग्निदोषादृशनौ तु यस्य नाशं गतो वातिकषण्डकाः साः इति एवमष्टौ विकृतिप्रकारा कर्मात्मकानामुपलक्षणीयाः गर्भस्य सद्यो अनुगतस्य कुक्षौ स्त्री पुंसामुदरस्थितानां किं लक्षणं कारणं इष्यते किं स्वरूपतां येन च यात्यपत्यं निष्ठीविका गौरवम् अङ्गसाद सतन्द्रप्रहर्षहृदये व्यथा च तृप्तिश्च बीजग्रहणं च योन्यां गर्भस्य सद्यो अनुगतस्य लिङ्गं सव्याङ्गचेष्टा पुरुषार्थिनी स्त्री स्वप्नपानशनशीलचेष्टा सव्यात्तगर्भा न च वृत्तगर्भा सव्यप्रदुक्ता स्त्रीमेव सूते पुत्रं त्वतो लिङ्गविपर्ययेन व्यामिश्रलिङ्गा प्रकृतिं तृतीयां गर्भोत्पत्तौ तु वनस्त्रियां यं जन्तुं व्रजेत् तत्सदृशं प्रसूते गर्भस्य चतुर्विधानि भूतानि माता पितृसम्भवानि आहारजानि आत्मकृतानि चैव सर्वस्य सर्वाणि भवन्ति देहे तेषां विशेषाद् बलवन्ति यानि भवन्ति माता पितृकर्मजानि तानि व्यवस्येत् सदृशत्वहेतुं सत्वं यथानुकमापि व्यवस्येत् कस्मात् प्रजां स्त्री विकृतां प्रसूते हीनाधिकाङ्क्षी विकलेन्द्रियां वा देहात् कथं देहमुपैति चान्यम् आत्मा सदा कैरनुबध्यते च बीजात्मकर्माशयकालदोषैर्मातुस्तथा आहारविहारदोषैः कुर्वन्ति दोषा विविधानि दुष्टा संस्थानवर्णेन्द्रियवैकृतानि वर्षासु काष्ठाश्मघनाम्बुवेगास्तरो सरितस्रोतसी संस्थितस्य यथैव कुर्यत् विकृतिं तथैव गर्भस्य कुक्षौ नियतस्य दोषाः भूतैः चतुभिः सहितासु सूक्ष्मैर्मनोजवा देहम् उपैति देहात् कर्मात्मकत्वात् न तु तस्य दृश्यं दिव्यं विना दर्शनमस्ति रूपं स सर्वगा सर्वशरीरभृच्च स विश्वकर्मा स च विश्वरूपाः स चेतना धातुरिति इन्द्रियश्च स नित्ययुक्स्वायुषा स एव रसात्मा आता पितृसम्भवानि भूतानि विद्यादशच्च देहे चत्वारि तत्रात्मनि संश्रितानि स्थितस्तथात्मा च चतुर्षु तेषु भूतानि माता पितृसम्भवानि रजश्च शुक्रं च वदन्ति गर्भे आप्यायते शुक्रमस्रोक् च भूतैर्यस्तानि भूतानि रसोद्भवानि भूतानि चत्वारि तु कर्मजानि यान्या मलिनानि विशन्ति गर्भं स बीजधर्मा ह्यपरापराणि देहान्तराणि आत्मनि याति याति रूपादिरूपप्रभवा प्रसिद्धा कर्मात्मकानां मनसो मनस्ताः भवन्ति ये त्वाकृतिबुद्धिभेदा रजस्तमस्तत्र च कर्महेतुः अतीन्द्रियैस्तैः अतिसूक्ष्मरूपैरात्मा कदाचिन्न वियुक्तरूपाः न कर्मणा न एव मनोमतिभ्यां न चापि अहङ्कारविकारदोषैः रजस्तमोभ्यां हि मनो अनुबद्धं ज्ञानं विना तत्र हि सर्वदोषाः गतिप्रवृत्त्योस्तु निमित्तमुक्तं मनस्य दोषं बलवच्च कर्म रोगाकुतसंशमनं किमेषां हर्षस्य शोकस्य च किं निमित्तं शरीरसत्त्वप्रभवा विकारा कथं न शान्ता पुनरापतेयुः प्रज्ञापराधो विषमा तथार्था हेतुस्तृतीया परिणामकाला सर्वामयानां त्रिविधा च शान्तिर्ज्ञानार्थकाला समयोगयुक्ताः धर्म्या क्रिया हर्षनिमित्तमुक्तास्तो अन्यथा शोकवशं नयन्ति शरीरसत्त्वप्रभवास्तु रोगास्तयोर्वृत्त्या न भवन्ति भूयाः रूपस्य सत्त्वस्य च ततिर्यान उक्तस्तदार्दिमहि स्वस्ति कश्चित् तयोर्वृत्ति क्रियते पराभ्यां धृति स्मृतिभ्यां परया धिया च सत्याश्रयवादिविधे यथोक्ते पूर्वं गतेभ्य प्रतिकर्म नित्यं जितेन्द्रियं नानुत्पतन्ति रोगास्तत्कालयुक्तं यदि नास्ति दैवं पुरा यत्कृतमुच्यते
च ते तत्पौरुषं यस्तु ह्य कर्म दृष्टं प्रवृत्तिहेतुर्विषमास दृष्टो निवृत्तिहेतुर्हि समास एव हेमन्तिकं दोषचयं वसन्ते प्रवाहयन् ग्रैष्मिकम् अभ्रकाले घनात्ते वार्षिकम् आशु सम्यक् प्राप्नोति रोगान् ऋतुजान् न जातु नरोहिताहार विहार सेवी समीक्षकारी विशेष्वसक्ताः दाता समासत्य पराक्षमावान् आप्तोपसेवी च भवत्य अरोगाः मतिर्वचा कर्म सुखानुबन्धं सत्वं विधेयं विशदा च बुद्धिः ज्ञानं तपस्तत्परता च योगे यथा स्थितं नानुत्पन्ति रोगाः। तत्र श्लोकः इह अग्निवेशस्य महार्थयुक्तं षट्त्रिंशकं प्रश्नगणं महर्षि अतुल्यगोत्रे भगवान् यथावत् नीर्तिवाण्यान् विवर्धनार्थम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते शारीरस्थाने अतुल्यगोत्रीयं शारीरं नाम द्वितीयोऽध्यायः। तृतीयोऽध्यायः अथातः खुड्डिकां गर्भावक्रान्तिं शारीरं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। पुरुषस्य अनुपहत रेतसाः स्त्रियाश्च अप्रदुष्ट योनि शोणित गर्भाशयया यदा भवति संसर्गः ऋतुकाले यदा च अनयोस्तथा युक्ते संसर्गे शुक्र शोणित संसर्गम अंतर्गर्भाशयगतं जीवो अवक्रामति सत्व संप्रयोगात् तदा गर्भो अभिनिर्वर्तते स सात्म्य रसोपयोगात् अरोगो अभिवर्धते सम्यक् उपचारैश्च उपचर्यमाणः ततः प्राप्तकालः सर्वेन्द्रियोपपन्नः परिपूर्ण शरीरो बलवर्ण सत्व सौहणन संपद उपेताः सुखेन जायते समुदाय देशां भावानां मातृजश्च अयं गर्भः पितृजश्च आत्मजश्च सात्म्यजश्च रसजश्च अस्ति च खलु सत्वम् ओपपादुकम् इति होवाच भगवान् आत्रेयः। न इति भरद्वाजः किं कारणं न हि माता न पिता न आत्मा न सात्म्यं न पान आशन भक्ष्य लेह उपयोगा गर्भं जनयति न च परलोकोद्यत्य गर्भं सत्वम् अवक्रामति। यदि हि माता पितारौ गर्भं जनयेतां भूयस्याः स्त्रियः पुमांसश्च भूयांसः पुत्रकामाः ते सर्वे पुत्रजन्माभिसन्धाय मैथुनधर्म आपद्यमानाः पुत्रान् एव जनयेत् ऋतुहितृवा दुहितृकामाः न तु काश्चित् स्त्रियः केचिद्वा पुरुषाः निरपत्याः स्युर् अपत्यकामा वा परिदेवयिरन् न च आत्मा आत्मानं जनयति। यदि हि आत्मा आत्मानं जनयेत् जातो वा जनयेत् आत्मनं जातो वा तच्छे भयत्वा अपि अयुक्तं न हि जातो जनयति सत्वात् न च अजातो जनत्य असत्वात् तस्मात् उभयथा अपि अनुपपत्तिः तिष्ठतु तावत् एतत् यद्यद् यम आत्माना आत्मानं शक्तो जनयितुं स्यात् न तु एनम् इष्टस्वेवं कथं योनिषु जनयेत् वशिनम् अप्रतिहत गतिं कामरूपिणं तेजो बल जवर्ण सत्व संहनन समुदित मजरम अरुजम अमरम एवं विधम ही आत्मानाम् इच्छत्यतो वा भूयः असात्म्यजश्च अयं गर्भः। यदि हि सात्म्यजः स्यात् तर्हि सात्म्यसेविनाम् एव एकान्तेन प्रजा स्यात् असात्मत्सेविनश्च निलिखेनेन आपत्याः स्युः तच्च उभयम् उभयत्रैव दृश्यते। अरसजश्च अयं गर्भः। यदि हि रसजः स्यात् न केचित् स्त्रीपुरुषेषु अनापत्याः स्युः न हि कश्चित् स्तेषां यो रसान्नोपयुक्ताङ्गे श्रेष्ठ रसोपयोगिनां चेत् गर्भः जायन्ते इति अभिप्रेतम् इति। एवं सत्याजो ओरभ्रमार्ग मायूर गोक्षीर दधि घृत मधु तैल सेन्धव इक्षुरस समुद्गाश लिभृतानाम् एकान्तेन प्रजा स्यात्। श्यामा कवर कोद्दालक कोरदूषक कंदमूल भक्षाश्च निखिलेन अनापत्याः स्युः तच्च उभयम् उभयत्र दृश्यते। न खलु अपि परलोकाद्दैत्यं सत्वं गर्भम् अवाक्रमयति। यदि हि एनम् अवक्रामेत् न अस्य किञ्चित् पौर्वदेहिकं स्यात् अविदितम् अश्रुतम् अदृष्टं वा स च तच्च न किञ्चिदपि स्मरति तस्मादेतत् ब्रूमहे अमातुरश्च अयं गर्भो अपितृजश्च अनात्मजश्च असात्म्यजश्च अरसजश्च न च अस्ति सत्वम् औपाधिकम् इति। न इति भगवान् आत्रेयः सर्वेभ्य एभ्यो भावेभ्यः समुदितेभ्यो गर्भो अभिनिर्वर्तते। मातुर्यश्च अयं गर्भः। न हि मातुर्विना गर्भोत्पत्तिः स्यात् न च जन्म जरायु जानान।
यानी खलु अस्य गर्भस्य मातृजानि यानि च अस्य मातृतः सम्भवतः सम्भवन्ति तानि अनुव्याख्यास्यामः तद्यथा त्वक् च लोहितं च मांसं च मेदश्च नाभिश्च हृदयं च क्लों च यकृत् प्लीहा च वृक्कौ च बस्तिश्च पुरुषाधानं च आमाशयश्च पक्वाशयश्च उत्तरगुदं च अधरगुदं च शूद्रान्त्रं च स्थूलान्त्रं च वपावहनं च इति मातृजानि पितृजश्च अयं गर्भः न पितृऋते गर्भोत्पत्तिः स्यात् न च जन्म जरायुजानां यानि खलु अस्य गर्भस्य पितृजानि यानि च अस्य पितृतः सम्भवतः सम्भवन्ति तानि अनुव्याख्यास्यामः तद्यथा केश श्मश्रु नख लोम दन्त अस्ति शिरा स्नायु धमन्यः शुक्रं च इति आत्मजश्च अयं गर्भः गर्भात्मा हि अन्तरात्मा यः तं जीव इति आचक्षते शाश्वतम् अरुजम् अजरम् अमरम् अक्षयम् अभेद्यम् अछेद्यम् अलोढ्यम् विश्वरूपं विश्वकर्मणाम् अव्यक्तम् अनादित्वम् अनधीनम् अक्षरम् अपि स गर्भाशयम् अनुप्रविश्य शुक्रशोणिताभ्यां संयोगम् इत्य गर्भत्वेन जनयत्य आत्मना आत्मानम् आत्मसंज्ञा हि गर्भे तस्य पुनरात्मनो जन्मादित्वात् न उपपद्यते तस्मात् न जात एवायं जातं गर्भं जनयति अजातो हि अयम् अजातं गर्भं जनयति स चैव गर्भः कालान्तरेण बाल आयु वस्थवीरभावान् प्राप्नोति स यस्याम् अवस्थायां वर्तते तस्यां जातो भवति या तु अस्य पुरस्कृता तस्यां जनिष्यमाणश्च तस्मात् स एव जातजश्च अजातश्च युक्तः भवति यस्मिंश्चित् एतद् उभयं सम्भवति जाततत्वं जनिष्यमाणत्वं च स जातो जन्यते स च एव अनागतेषु अवस्थान्तरेषु अजातो जनयत्य आत्मना आत्मानं सतो हि अवस्थान्तरगमनं मात्रमेव हि जन्म च उच्यते तत्र तत्र वयसि तस्याम् अवस्थायां यथा सताम् एव शुक्रशोणितजीवानां प्राक् संयोगात् गर्भत्वं न भवति तच्च संयोगात् भवति यथा सतस्तस्यैव पुरुषस्य प्रागपत्यात् पितृत्वं न भवति तच्च अपत्यात् भवति तथा सततस्तस्यैव गर्भस्य तस्याम् अवस्थायां जातत्वम् अजातत्वं च उच्यते न खलु गर्भस्य न च मातृ न पितृ न च आत्मनः सर्वभावेषु यथेष्टकारित्वम् अस्ति ते किञ्चित् स्ववशात् कुर्वन्ति किञ्चित् कर्मवशात् क्वचित् च येषां करणशक्तिर्भवति क्वचित् न भवति यत्र सत्त्वादिकरणसम्पत्तात् यथा बलमेव यथेष्टकारित्वम् अतोऽन्यथा विपर्ययः न च करणम् आत्मा सम्भवति गर्भजनने दृष्टं च इष्टा योनिरैश्वर्यं मोक्षश्च आत्मवत् भिरात्माय यत्तं न हि अन्याः सुखदुःखयोः कर्ता न च अन्यतो गर्भो जायते जायमानः न अहङ्कारो उत्पत्तिरबीजात् यानि तु खलु अस्य गर्भस्य आत्मजानि यानि च अस्य आत्मतः सम्भवतः सम्भवन्ति तानि अनुव्याख्यास्यामः तद्यथा तासु योनिषु उत्पत्तिर आयुर आत्मज्ञानं मन इंद्रियाणि प्राणापानौ प्रेरणं धारणम् आकृति स्वरवर्ण विशेषः सुख दुःखे इच्छा द्वेषो चेतना धृतिर्बुद्धिः स्मृतिरहंकारः प्रयत्नश्चैति आत्मजानि सात्मेजश्चायं गर्भः न हि असात्म्यात् सेवित्वम् अंतरेण स्त्री पुरुषयोर् वन्द्यत्वम् अस्ति गर्भेषु वा अपि अनिष्टो भावः यावत् खलु असात्म्य सेविनां स्त्री पुरुषाणां त्रयो दोषाः प्रकुपिताः शरीरम् उपसर्पन्तो न शुक्रशोणित गर्भाशय उपघाताय उपपद्यन्ते तावत् समर्था गर्भजननाय भवन्ति सात्म्य सेविनां पुनः स्त्री पुरुषाणाम् अनुपहत शुक्रशोणित गर्भाशय क्षयाणां ऋतुकाले सन्निपतितानां जीवस्य अनवक्रमणात् गर्भा न प्रादुर्भवन्ति न हि केवलं सात्म्यज एव अयं गर्भः समुदयो अत्र कारणम् उच्यते यानि खलु अस्य गर्भस्य सात्म्यजानि यानि चस्य सात्म्यतः सम्भवतः सम्भवन्ति तानि अनुव्याख्यास्यामः तद्यथा आरोग्यम् अनालस्यम् अलोलुपत्वम् इन्द्रियप्रसादः स्वरवर्ण बीजसम्पत् प्रहर्ष भूयस्त्वं चैति सात्म्यजानि रसजश्चायं गर्भः न हि रसादृते मातुः प्राणयात्रापि स्यात् किं पुनर्गर्भजन्म न च एव असम्यक् उपयुज्यमाना रसा गर्भम् अभिनिर्वर्तयन्ति न च केवलं सम्यक् उपयोगात् एव रसानां गर्भाम् अभिनिर्वृत्तिर्भवति समुदायो अपि अत्र कारणम् उच्यते यानि तु खलु अस्य गर्भस्य रसजानि यानि च अस्य रसतः सम्भवतः सम्भवन्ति तानि अनुव्याख्यास्यामः तद्यथा शरीरस्य अभिनिर्वृत्तिरभिवृद्धिः प्राण अनुबद्धस्तृप्तिः पुष्टिरुत्साहश्च इति रसजानि अस्ति खलु सत्वम् औपपादुकं यज्जीवं स्पृक् शरीरेण अभिसम्बध्नाति यस्मिन्
अपगमन पुरस्कृते शीलमस्य व्यावर्तते भक्तिर्विषयस्यते सर्वेन्द्रियाणि उपतप्यन्ते बलं हीयते व्याधय आप्यायन्ते यस्माद् हीनः प्राणाज्जहाति यद् इन्द्रियाणाम् अभिग्राहकं च मन इति अभिधीयते तच्च विधम् आख्याते शुद्धं राजसं तामसम् इति येन अस्य खलु मनो भूयिष्ठं तेन द्वितीयायाम् आजातौ संप्रयोगो भवति यदा तु तेन एव शुद्धेन संयुज्यते तदा च इतर अतिक्रांतया अपि स्मरति स्मार्तं हि ज्ञानम् आत्मनस्तस्य एव मनसो अनुबन्धात् अनुवर्तते यस्माद् अनुवृत्तिं पुरस्कृत्य पुरुषो जाति स्मरति उच्यते यानि खलु अस्य गर्भस्य सत्वजानि यानि अस्य सत्वतः सम्भवतः सम्भवन्ति तानि अनुव्याख्यास्यामः तद्यथा भक्ति शीलं शौचं द्वेषः स्मृतिर्मोहस्त्यागो मात्सर्यं शौर्यं भयं क्रोधस्तन्द्रा उत्साहस्तैक्ष्ण्यं मार्दवं गाम्भीर्यं मन अवस्थितम् इति एवं आदयश्च अन्ये ते सत्वविकारा यानि उत्तरकालं सत्वभेदम् अधिकृत्य उपदेक्ष्यामः नानाविधानि खलु सत्वानि तानि सर्वाणि एकपुरुषे भवन्ति न च भवन्ति एककालम् एकं तु प्रायो अवृत्त्याः एवं अयं नानाविधानाम् येषां गर्भकराणां भावानां समुदायादि अभिनिर्वर्तते गर्भः यथा कूटागारं नानाद्रव्यसमुदायात् यथा वा रथो नानारथाङ्कात् समुदायात् तस्मात् एतद् उवाचां मातृजश्चायं गर्भः पितृजश्च आत्मजश्च सात्मजश्च रसजश्च अस्ति च सत्वम् ओपपादुकम् इति होवाच भगवान् आत्रेयः भरद्वाज उवाच यद्यं येषां नानाविधानां गर्भकराणां भावानां समुदाय अभिनिर्वर्तते गर्भः कथम् अयं सन्धीयते यदि चापि सन्धीयते कस्मात् समुदायप्रभावः सन् गर्भो मनुष्यविग्रहेण जायते मनुष्यश्च मनुष्यप्रभवः उच्यते तत्र च इदम् एतदस्य आत्मनुष्यो मनुष्यप्रभवस्तस्माद् एव मनुष्यविग्रहेण जायते यथा गौर्प्रभवः यथा च अश्वप्रभवः इति एवं सति यदुक्तम् अग्रे समुदायात्मक इति तद्युक्तं यदि च मनुष्यो मनुष्यप्रभवः कस्मात् जड़ अंध कुब्ज मुकवाम वामन मिम्मिन व्यंग उन्मत्त कुष्ठ किलासिभ्यो जाताः पितृसदृशरूपा न भवन्ति अथात्रापि बुद्धिरेवं स्यात् स्वेन एव अयम् आत्मा चक्षुषा रूपाणि वैत्ति श्रोत्रेण शब्दान् घ्राणेन गन्धान् रसेन रसान् स्पर्शनेन स्पर्शान् बुद्ध्या बोधव्यम् इति अनेन हेतुना न जडादिभ्यो जाताः पितृसदृशा भवन्ति अत्रापि प्रतिज्ञा हानिदोषाः स्यात् एवम् उक्ते हि आत्मास्त्व इन्द्रियेषु च न्याः स्यादसत्त्वसंज्ञः यत्र च एतदुभयं सम्भवति ज्ञत्वम् अज्ञत्वं च स विकारश्च आत्मा यदि च दर्शन आदिभिरात्मा विषयान् वेत्ति निरिन्द्रियो दर्शनादिभिर्हादज्ञः स्यात् अज्ञत्वाद् अकारणत्वाच्च नात्मा इति वाग्वस्तुमात्रम् एतद् च शमनार्थं स्यात् इति उवाच भरद्वाजः आत्रेयः उवाच पुरस्ताद् एतत् प्रतिज्ञातं सत्वं जीवं स्पृक्शरीरेण अभिसम्बध्नाति यस्मात्तु समुदायप्रभवः सन् स गर्भः मनुष्यविग्रहेण जायते मनुष्यो मनुष्यप्रभवश्च इति उच्यते तद् वक्ष्यामः भूतानां चतुर्विधा योनिर्भवति जरायु अंड स्वेद औद्भिदः तासां खलु चतुस्रूणाम् अपि योनिनाम् एकेका योनिरपरिसंख्येय भेदा भवति भूतानाम् आकृति विशेषा परिसंख्येयत्वात् तत्र जरायुजानाम् अंडजानां च प्राणिनामेते गर्भकरा भावां यां योनिम् आपद्यन्ते तस्यां योनौ तथा रूपा भवन्ति यथा कनक रजत ताम्र त्रपु सीस कान्यासिच्यमानानि तेषु मधुच्छिष्ट विग्रहेषु तानि यदा मनुष्य बिम्बम् आपद्यन् एते तदा मनुष्य विग्रहेण जायन्ते तस्मात् समुदाय प्रभवः सन् गर्भो मनुष्य विग्रहेण जायते मनुष्यश्च मनुष्यप्रभवः उच्यते तद्योनित्वात् यच्च उक्तं यदि च मनुष्यो मनुष्यप्रभवः कस्मात् न जडादिभ्यो जाताः पितृसदृशरूपा भवन्ति इति तत्र उच्यते यस्य हि अंगावयवस्य बीजभाग उपतप्तो भवति तस्य अंग अवयवस्य विकृतिरुपजायते नोपजायते च अनुतापात् तस्मात् उभयोर उपपत्तिरपि अत्र सर्वस्य च आत्मजानि इन्द्रियाणि तेषां भावाभाव हेतुर्दैवः तस्माद् नैकान्ततो जडादिभ्यो जाताः पितृसदृशरूपो भवन्ति न च आत्मा सत्त्व सर्वेन्द्रियेषु न्याः असत्सु वा भावत्यज्ञाः न ह्यसत्त्वाः कदाचित् आत्मा सत्त्वविशेषाच्चोपलभ्यते ज्ञानविशेष इति भवन्ति च अत्र न कर्तुः इन्द्रियाभावात् कार्यज्ञानं प्रवर्तते या क्रिया वर्तते भावैः सा विना तैर्न वर्तते जानत्नापि मृदो अभावात् कुम्भकृत् प्रवर्तते
श्रूयतां चेदम् अध्यात्म आत्मज्ञानबलं महत् इन्द्रियाणि च संक्षिप्य मनः संक्षिप्य चञ्चलं प्रविश्याध्यात्म आत्मज्ञाः स्वे ज्ञाने पर्यवस्थिताः सर्वत्राहितज्ञानाः सर्वभावान् परीक्षते गुरुन्निष्व चेदम् अपरं भरद्वाज विनिर्णयम् निर्वृत्तिरिन्द्रियवाक्चेष्टाः सुप्ताः स्वप्नगतो यदा विषयान् सुखदुःखे च वेत्ति नाज्ञो अप्यथः स्मृतः नात्मज्ञादृते च एकं ज्ञानं किञ्चित् प्रवर्तते न हि एको वर्तते भावो वर्तते नपि अहेतुकाः तस्माज्ञाः प्रकृतिश्चात्मा दुष्टा कारणमेव च सर्वम् एतद्भरद्वाज निर्णीतं जहि संशयम्। तत्र श्लोको हेतुर्गर्भस्य निर्वृत्तौ वृद्धौ जन्मनि च यः पुनर्वसुम् अतिर्या च भरद्वाजमतिश्चर्या प्रतिज्ञा अप्रतिषेधश्च विशदश्च आत्मनिर्णयाः गर्भावक्रान्तिम् उद्दिश्य खुड्डिकां तत्प्रकाशितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते शारीरस्थाने खुड्डिका गर्भावक्रान्ति शारीरं नाम तृतीयोऽध्यायः। चतुर्थो अध्यायः अथातो महतीं गर्भावक्रान्तिं शारीरं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः यतश्च गर्भः सम्भवति यस्मिनश्च गर्भसंज्ञा यद्धिकारश्च गर्भः यथा च अनुपूर्व्याभिनिर्वर्तते कुक्षौ यश्चास्य वृद्धिहेतुः यतश्च अस्य जन्म भवति यतश्च जायमानः कुक्षौ विनाशं प्राप्नोति यतश्च कार्त्स्नेन अविनश्यन विकृतिम आपद्य तदनुव्याख्यास्यामः मातृतः पितृतः आत्मतः सात्मतो रसतः सत्वत इति एतेभ्यो भावेभ्यः समुदितेभ्यो गर्भः सम्भवति तस्य ये अवयवा यतो यतः सम्भवतः सम्भवन्ति तान् विभज्य मातृजादीन् अवयवान् पृथक् पृथक् उक्तमग्रे शुक्रशोणित जीव संयोगे तु खलु कुक्षिगते गर्भसंज्ञा भवति गर्भस्तु खलु अंतरिक्ष वायवग्नितोय भूमि विकारश्चेतना अधिष्ठानभूतः एवं अन्यायुक्ता पंचमहाभूत विकार समुदायात्मको गर्भचेतनाधिष्ठानभूतः स हि अस्य षष्ठो धातुरुक्तः यया च अणुपूर्व्याभिनिर्वर्तते कुक्षौ तां व्याख्यास्यामः गते पुराणे रजसि नवे च अवस्थिते शुद्धस्नातां स्त्रियम् अव्यापन्न योनि शोणित गर्भाशया ऋतुमत् आचक्ष्महे तया सह तथा भूतया तदा पुमान् व्यापन्न बीजो मिश्रीभावं गच्छति तदा तस्य हर्षोदीरितः परः शरीरधात्वात्मा शुक्रभूतो अंगाद अंगात् संभवति स तथा हर्षभूतेन नात्म इंदिरितश्च अधिष्ठितश्च बीज रूपो धातुः पुरुष शरीरादः अभिनिष्पत्त्यौश्चितेन यथा गर्भाशयम् अनुप्रविश्यार्थ वेनाभि संसर्गमेति तत्र पूर्वं चेतना धातुः सत्वकरणो गुणग्रहणाय प्रवर्तते स हि हेतुः कारणं निमित्तमक्षरं कर्ता मंता वेदिता बोद्धा द्रष्टा धाता ब्रह्मा विश्वकर्मा विश्वरूपा पुरुषा प्रभवो अव्ययो नित्यो गुणी ग्रहणं प्रधानम् अव्यक्तं जीवोज्ञः पुद्गलश्चेतनावान् विभुर्भूतात्मा च इंद्रियात्मा च अंतरात्मा च इति स्वगुणोपादान काले अंतरिक्षं पूर्वतरम् अन्येभ्यो गुणेभ्य उपादत्ते यथा प्रलयात्ते भूतान्य अक्षरभूता आत्मा सत्वोपपादनः पूर्वोत्तरम आकाशं सृजति ततः क्रमेण व्यक्तरगुणान् धातून् वायवादिकांश्चतुराः तथा देहग्रहणे अपि प्रवर्तमानाः पूर्वतरम् आकाशम् एव उपादत्ते ततः क्रमेण व्यक्ततरगुणान् धातून् वायवादिकांश्चतुराः सर्वमपि तु खलु एतद्गुणा उपादानम् अनुना कालेन भवति स सर्वगुणान् गर्भत्वम् आपन्नः प्रथमे मासि सम्मूर्छितः सर्वधातु कलुषीकृतः खेटभूतो भवति व्यक्त विग्रह सत्सद्भूतांगावयवः द्वितीय मासी घन संपद्यते पिंडः पेशी अर्बुदं वा तत्र घनः पुरुषः पेशी स्त्री अर्बुदं नपुंसकम् तृतीय मासी सर्वेन्द्रियाणि सर्वांगव्यवश्च योगपद्येन अभिनिर्वर्तन्ते तत्र अस्य केचित् अंगावयवा मातृजादीन् अवयवान् विभज्य पूर्वमुक्ता यथावत् महाभूत विकार प्रविभागेन तु इदानम् इस्य तांशैव अंगावयवान् कांश्चित् पर्यायान्तरेण अपरांश अनुव्याख्यास्यामः मातृजादयो अपि अस्य महाभूत विकारा एव तत्रस्य आकाशात्मकं शब्दः श्रोत्रं लाघवं सूक्ष्मं विवेकश्च वायवात्मकं स्पर्शनं रोक्षं प्रेरणं धातुव्यूहनं चेष्टाश्च शारीर्यः अग्रात्मकं रूपं दर्शनं प्रकाशः पक्तिरोष्णं च अपात्मकं रसो रसनं शैत्यं मार्दवं स्नेहः क्लेदश्च पृथिव्यात्मकं गन्धोघ्राणं गौरवं स्थैर्यं मूर्तिश्च इति एवमयं लोकसम्मितः पुरुषः यावन्तो हि लोके मूर्तिमन्तो भावविशेषस्तावन्तः पुरुषे यावन्तः पुरुषे तावन्तो लोके इति बोधास्तु एवं द्रष्टुम् इच्छन्ति एवं अस्य इन्द्रियाणि अंग अवयवाश्च यौगपद्येन
अन्ते अन्यत्र तेभ्यो भावेभ्यो यस्य जातस्य उत्तरकालं जायन्ते तद्यथा दन्ता व्यञ्जनानि व्यक्तिभावस्तथा युक्तानि च अपराणि एषा प्रकृतिः विकृतिः पुनरतो अन्यथा सन्ति खलु अस्मिन् गर्भे केचित् नित्याभावाः सन्ति च अनित्याः केचित् तस्य य एव अङ्गव्यवाः सन्तिष्ठन्ते त एव स्त्रीलिङ्गं पुरुषलिङ्गं नपुंसकलिङ्गं वा बिभ्रति तत्र स्त्रीपुरुषयोर्यो वैशेषिका भावाः प्रधानसंश्रया गुणसंश्रयाश्च तेषां यतो भूयस्त्वं ततो अन्यतरभावाः तद्यथा क्लैब्यं भीरुत्वम् अवैशारद्यं मोहो अनवस्थानाम् अदो गुरुत्वम् असहनं शैथिल्यं मार्दवं गर्भाशय बीजभाग अस्तथा युक्तानि च पराणि स्त्रीकराणि अतो विपरीतानि पुरुषकराणि उभयभागावयवा नपुंसककराणि भवन्ति तस्य यत्कालम् एव इन्द्रियाणि सन्तिष्ठन्ते तत्कालमेव चेतसि वेदना निर्बन्धं प्राप्नोति तस्मात् तदा प्रभृति गर्भः स्पन्दते प्रार्थयते च जन्मान्तर अनुभूतं यत्किञ्चित् तैर्दौरुध्यम् आचक्षते वृद्धाः मातृजं चस्य हृदयं मातृहृदयेन अभिसंवृद्धं भवति रसवाहिनीभिः संवाहिनीभिः तस्मात् तयोस्तभिर्भक्तिः संस्पन्दते तच्चैव कारणम् एव क्षमाणा न द्वैरुदस्य सैव विमानिनं गर्भम् इच्छन्ति कर्तुं विमान न ह्यस्य दृश्यते विनाशो विकृतिर्वा समान योगक्षेमो हि तदा भवति गर्भेण केषुचिद् अर्थेषु माता तस्मात् प्रियहिताभ्यां गर्भिणीं विशेषेण उपचरन्ति कुशलाः तस्या गर्भापत्येत् द्वैहृदयस्य च विज्ञानार्थं लिङ्गानि समासेन उपदेक्ष्यामः उपचारसाधनं हि अस्य ज्ञानं च लिङ्गतः तस्माद्दिष्टो लिङ्गोपदेशः तद्यथा आर्तव अदर्शनम् अस्य संश्रवणम् अनन्न अभिलाषच्छर्दिर अरोचको अम्लकामता च विशेषेण श्रद्धा प्रणयन उच्चावचेषु भावेषु गुरुगात्रत्वं चक्षुषोर्ग्लानिः स्तनयोः स्तन्यम् ओष्ठयोः स्तनमण्डलयोश्च कार्ष्ण्यम् अत्यर्थं श्वयतुः पादयोरिश्चलोम राज्योद्गमो योन्याश्चाटालत्वमिति गर्भे पर्यागते रूपाणि भवन्ति सा यत् अधिगच्छेद तदस्य हि तदा दद्यात् अन्यत्र गर्भोपघातकरेभ्यो भावेभ्यः गर्भोपघातकरस्तु इमे भावा भवन्ति तद्यथा सर्वमति गुरु उष्ण तीक्ष्णं दारुणश्च चेष्टाः इमानश्च अन्यान् उपदिशन्ति वृद्धाः देवता रक्षो अनुचर परिरक्षणार्थं न रक्तानि वासांसि विब्रूयान्न मदकराणि मद्यान्यभ्यवहरेन्न यानम् अधिरोहो इन्न मांसम् अश्नुयात् सर्वेन्द्रिय प्रतिकूलांश भावान् दूरतः परिवर्जयेत् यच्चन्यदपि किञ्चित् स्त्रियो विद्युः तीव्रायां तु खलु प्रार्थनायां कामम् अहितम् अपि अस्यै हितेन उपहितं दद्यात् प्रार्थनेन अविनयनार्थं प्रार्थना असन्धारणाधिवायुः प्रकुपितो अन्तः शरीरम् अनुचरन् गर्भस्यापद्यमानस्य विनाशं वैरूप्यं वा कुर्यात् चतुर्थे मांसि स्थिरत्वम् आपद्यते गर्भः तस्मात् तदा गर्भिणी गुरुगात्रत्वम् अधिकम् आपद्यते विशेषेण पंचमे मासी गर्भस्य मांस शोणित उपचयो भवत्यम् अधिकम् अन्येभ्यो मासेभ्यः तस्मात् तदा गर्भिणी कार्शम् आपद्यते विशेषेण षष्ठे मासी गर्भस्य बलवर्ण उपचयो भवति अधिकम् अन्येभ्यो मासेभ्यः तस्मात् तदा गर्भिणी बलवर्णहानिम् आपद्यते विशेषेण सप्तमे मासी गर्भः सर्वैः भावैः आप्यायते तस्मात् तदा गर्भिणी सर्वाकारैः क्लान्ततमा भवति अष्टमे मासी गर्भश्च मातृतो गर्भतश्च माता रसहारिणीभिः संवाहिनीभिः मुहुर्मुहुर्ओजाः परस्परत आददाते गर्भस्य असम्पूर्णत्वात् तस्मात् तदा गर्भिणी मुहुर्मुहुर्मुदा युक्ता भवति मुहुर्मुहुश्च म्लाना तथा गर्भः तस्मात् तदा गर्भस्य जन्म व्यापत्तिं भवति ओजसो अनवस्थितत्वात् तं च एव अर्थम् अभिसमीक्ष्य अष्टमांसम् अगण्यम् इति आचक्षते कुशलाः तस्मात् तस्मिन् एकदिवसातिक्रान्ते अपि नवमं मासम् उपदाय प्रसवकालम् इति आहुर् आदशमात् मासात् एतावान् प्रसवकालः वैकारिकम् अतः परं कुक्षावस्थानं गर्भस्य एवमनया अनुपूर्व्याभिनिर्वर्तते कुक्षौ मात्रादीनां खलु गर्भकराणां भावानां सम्पदस्तथा वृत्तस्य सौष्ठवात् मातुर्यश्च एव उपस्नेहो उपस्वेदाभ्यां कालपरिणामात् स्वभाव संसिद्धश्चैव कुक्षौ वृद्धिं प्राप्नोति मात्रादीनामेव तु खलु गर्भकराणां भावानां व्यापत्ति निमित्तमस्य जन्म भवति यहि अस्य कुक्षौ वृद्धिहेतु समाख्याता भावास्तेषां विपर्याद उदरे विनाशम् आपद्यते अथवा अपि अचिरजातः स्यात् यतस्तु कार्स्नेन
आविनश्यन् विकृतिमापद्यते तदनुव्याख्यास्यामः। यदा स्त्रिया दोषप्रकोपण उक्तान्यासेवमाणाया दोषाः प्रकुपिताः शरीरमुपसर्पन्तः शोणितगर्भाशया उपपद्यन्ते नस्य कार्त्स्नेन शोणितगर्भाशयो दूषयन्ति तदियं गर्भ लभते स्त्री तदा तस्य गर्भस्य मातृजानाम् अवयवानाम् अन्यतमो अवयवो विकृतिमापद्यत एको अथवा अनेके यस्य यस्य हि अवयवस्य बीजे बीजभागे वा दोषाः प्रकोपमापद्यन्ते तं तम् अवयवं विकृतिराविशति। यदा हि अस्य शोणिते गर्भाशय बीजभागः प्रदोषम् आपद्यते तदा बन्ध्यां जनयति। यदा पुनरस्याः शोणिते गर्भाशय बीजभाग अवयवः प्रदोषम् आपद्यते तदा पूति प्रजां जनयति। यदा त्वस्य शोणिते गर्भाशय बीजभाग अवयवः स्त्रीकराणां च शरीरबीजभागानाम् एकदेशः प्रदोषम् आपद्यते तदा स्त्याकृति भूयिष्ठा स्त्रियं वार्ताणां जनयति तां स्त्रीव्यापदम् आचक्षते। एवमेव पुरुषस्य यदा बीजे बीजभागः प्रदोषमापद्यते तदा बन्ध्यं जनयति। यदा पुनरस्य बीजे बीजभाग अवयवः प्रदोषमापद्यते तदा पूतिप्रजं जनयति। यदा त्वस्य बीजे बीजभाग अवयवः पुरुषकराणां च शरीरबीजभागानाम् एकदेशः प्रदोषमापद्यते तदा पुरुषाकृति भूयिष्ठं पुरुषं तृणपुत्रिकं नाम जनयति तां पुरुषव्यापदम् आचक्षते। एतेन मातृजानां पितृजानां च अवयवानां विकृतिव्याख्यायेन सात्म्यजानां रसजानां सत्त्वजानां च अवयवानां विकृतिर्व्याख्याता भवति। निर्विकारः परस्त्वात्मा सर्वभूतानां निर्विशेषः सत्त्वशरीरयोस्तु विशेषाद् विशेष उपलब्धिः। तत्र त्रयः शरीरदोषा वातपित्तश्लेष्माणः ते शरीरं दूषयन्ति। द्वौ पुनः सत्त्वदोषो रजस्तमश्च तौ सत्त्वं दूषयतः ताभ्यां च सत्त्वशरीराभ्यां दुष्टाभ्यां विकृतिरुपजायते नोपजायते च अप्रदुष्टाभ्यां। तत्र शरीरं योनिर्विशेषात् चतुर्विधम् उक्तम् अग्रे। त्रिविधं खलु सत्त्वं शुद्धं राजसं तामसम् इति। तत्र शुद्धम् अदोषमख्यातं कल्याण अंशत्वात् राजसं सदोषमख्यातं रोष अंशत्वात् तामसमपि सदोषमख्यातं मोह अंशत्वात्। तेषां तु त्रयाणामपि सत्त्वानाम् एकैकस्य भेदाग्रम् अपरिसङ्ख्येयं तरतमयोगात् शरीरयोनिविशेषेभ्यश्च अन्ययोनि अणुविधानत्वाच्च। शरीरं हि अपि सत्त्वम् अनुविधीयते सत्त्वं च शरीरं तस्मात् कतिचित् सत्त्वभेदान् अणुका अभिनिर्देशेन निदर्शनार्थम् अनुव्याख्यास्यामः। तद्यथा शुचिं सत्याभिसन्नं जितात्मानं संविभागिनं ज्ञान विज्ञान वचन प्रतिवचन संपन्नं स्मृतिमन्तं कामक्रोध लोभ मान मोह ईर्षा हर्ष अमर्षपेतं समं सर्वभूतेषु ब्रह्मं विद्यात्। इज्जा अध्ययन व्रत होम ब्रह्मचर्य परम अतिथि व्रतम उपशांत मदमान राग द्वेष मोह लोभ रोषम प्रतिभा वचन विज्ञान उपधारण शक्ति संपन्नम आर्षम विद्यात्। ऐश्वर्यवंतम आदेय वाक्यम यजमानम शूरम ओजस्विनम तेजस उपेतम अक्लिष्ट कर्मणाम दीर्घदर्शिनम धर्मार्थ काम अभिरहितम ऐन्द्रम विद्यात्। लेखास्थवृत्तम प्राप्तकारिणम असंप्रहार्यम उत्थानवंतम स्मृतिमंतम ऐश्वर्यम लंभिनम व्यपगत राग ईर्षा द्वेष मोहम याम्यम विद्यात्। शूरम धीरम शुचिम अशुचि द्वेषिणम यजमानम अंबो विहार रतिम अक्लिष्ट कर्माणम स्थानकोप प्रसादम वारुणम विद्यात्। स्थानमान उपभोग परिवार संपन्नम धर्मार्थ काम नित्यम शुचिम सुख विहारम व्यक्तकोप प्रसादम कौबेरम विद्यात्। प्रिय नृत्य गीत वादित्र उल्लापक श्लोक आख्यायिका इति हास्य पुराणेषु कुशलम गंधमाल्यानुलेपन वसन स्त्री विहार काम नित्यम अनुसूयकम गांधर्वं विद्यात्। इति एवं शुद्धस्य सत्वस्य सप्तविधं भेदांशं विद्यात् कल्याण अंशत्वात् तत्संयोगात् तु ब्राह्मम् अत्यंत शुद्धं व्यवस्येत्। शूरं चंडम असूयकम ऐश्वर्यवंतम औपधिकम रौद्रम अनुनुक्रोशम आत्मपूजकम आसुरम विद्यात्। अमर्षिणम अनुबंधकोपम छिद्र प्रहारिणम क्रूरम आहारातिमात्र रुचिम आमिष प्रियत्वम स्वप्न आयास बहुलम ईर्षुम राक्षसम विद्यात्। महाशनम स्त्रैणम स्त्री रहस कामम अशुचिम शुचिद्वेषिणम भीरुम भीषयितारम विकृति विहार आहारशीलम विकृत विहार आहारशीलम पैशाचम विद्यात्। क्रुद्ध शूरम अक्रुद्ध भीरुम तीक्ष्णम आयास बहुलम संत्रस्त गोचरम आहार विहार परम सार्पम विद्यात्। आहार काम अति दुःखशील आचार उपचारम असूयकम असंविभागिनम अतिलोलुपम अकर्मशीलम प्रेतम विद्यात्। अनुशक्त कामम अजस्रम आहार विहार परम अनवस्थितम अमर्षणम असंचयम शाकुणम विद्यात्। इति एवं खलु राजसस्य सत्वस्य षड्विधं भेदांश विद्यात् रोषांशत्वात्। निराकरिषुम अमेधसम जुगुप्सित आचार आहारम मैथुन परम स्वप्नशीलम पाशवम विद्यात्। भीरुम अबुधम आहार लुब्धम अनवस्थितम अनुशक्त काम क्रोधम शरणशीलम तोय कामम मात्स्यम विद्यात्। अलसम केवलम अभिनिविष्टम आहारे
सर्वबुद्ध्यङ्गहीनं वानस्पत्यं विद्यात् इति एवं तामसस्य सत्त्वस्य त्रिविधं भेदांशं विद्यात् मोहांशत्वात् इति अपरिसङ्ख्यभेदानां त्रयाणामपि सत्त्वानां भेद एकदेशो व्याख्यातः शुद्धस्य सत्त्वस्य सप्तविधो ब्रह्मार्षि शक्र यम वरुण कुबेर गंधर्व सत्वानुकारेण राजसस्य षड्विधो दैत्य पिशाच राक्षस सर्प प्रेत शकुनि सत्वानुकारेण तामसस्य त्रिविधाः पशु मत्स्य वनस्पति सत्वानुकारेण कथं च यथा सत्वम् उपचाराः स्यादिति केवलश्चायम् उद्देशो यथा उद्देष्टं निर्दिष्टो भवति गर्भावक्रांति संप्रयुक्तः तस्य च अर्थस्य विज्ञाने सामर्थ्यं गर्भकराणां च भावानां अनुसमाधिः विधातश्च विघातकराणां भावानाम् इति तत्र श्लोकः निमित्तम् आत्मा प्रकृतिर्वृद्धि कुक्षौ क्रमेण च वृद्धिहेतुश्च गर्भस्य पंचार्थाः शुभसंज्ञिताः अजन्मनि च यो हेतुर्विनाशे विकृतावपि इमां स्त्रीन् अशुभान् भावान् आहुर्गर्भ विघातकान् शुभाशुभ समाख्यातान् अष्टौ भावान् इमान् भिषक् सर्वथा वेदाय सर्वान् स राज्ञा कर्तुमर्हति अवाप्नुपायान् गर्भस्य स एवं ज्ञातुमर्हति ये च गर्भाभिगतोक्ता भावास्तांश्चाप्य उदराधिः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते शारीरस्थाने महति गर्भावक्रान्ति शारीरं नाम चतुर्थोऽध्यायः। आतुर्रक्षास्तोत्र कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां नागापिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तुनिवासाश्च पान्तु त्वां ते नमस्कृताः पान्तु त्वन्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यान् अपानन्ते पर्जन्याभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्यादिश श्रोत्रे चन्द्रमा पातु ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि औषधयस्तथा आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरशिरः पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो एतादेहे विशेषेण तव नित्या हि देवताः एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि स्वस्ति ते भगवान् ब्रह्मा स्वस्ति देवाश्च कुर्वतां स्वस्ति अग्निश्चैव वायुश्च स्वस्ति देवास इन्द्रगाः पितामह कृता रक्षा स्वस्ति आयुर्वर्धतां तव ईतयस्ते प्रशाम्यन्तु सदा भवगतव्यताः इति स्वाहा एतैर्वेदात्मकैर्मन्त्रैः कृत्याद्यादिविनाशैः मयेव कृतरक्षस्त्वं दीर्घमायुरवाप्नुहि। धन्यवाद।